नमस्ते प्रिय प्रेक्षकाः। अहं मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् तृतीयदशकात् उद्धृतः तृतीयः श्लोकः पठामि। अथ श्लोकः। कृपाते जाता चेत् किमिव न हि लभ्यं तनुभृदा मदीयक्लेशौघ प्रशमनदशा नाम कियती नगे के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ताः विदधते। अथ अस्य श्लोकस्य पदच्छेदः। कृपा ते जाता चेत् किम् इव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोके अस्मिन् अनिशम् अयि शोकाभिरहिताः भवद्भक्ताः मुक्ताः सुखगतिम् असक्ताः विदधते। अथ अन्वयः। ते कृपा जाता चेत् तनुभृतां किम् इव न हि लभ्यं मदीयक्लेशौघप्रशमनदशा नाम कियती अयि अस्मिन् लोके के भवद्भक्ताः अनिशं शोकाभिरहिताः मुक्ताः असक्ताः सुखगतिं न विदधते। अथ श्लोकस्य सारांशः। यदि भवतः कारुण्यमस्ति चेत् शरीरिणां कृते किं न लभ्यं मम रोगक्लेशानाम् अपि निवारणं भवतः अनुग्रहेण निस्सारं भवति। हे भगवन् गुरुवायुपुरेश, अस्मिन् लोके भवतः बहवः भक्ताः सदा दुःखरहिताः भूत्वा जीवन्मुक्ताः सन्तः आसक्तिं विना सुखगतिं प्राप्ताः सन्ति। धन्यवादः।